श्रीगुरुभ्यो नमः। सर्वेभ्यः टीम त्रयीपति स्वागतम्। योगनिद्रा स्वरूपेण भगवती माया विष्णुं समुत्थापयति। ब्रह्मा स्वस्य संरक्षणार्थं योगनिद्राम् अतः एव प्रार्थितवान्। तदर्थम् उत्थितः महाविष्णुः शङ्खेन चक्रेण च आयुधैः सहितः सन् मधुकैटभाभ्यां सह युद्धं कर्तुं प्रवर्तते। परन्तु तावपि असुरौ विष्णोः एव अंशादुत्पन्नौ इति कारणतः तयोः सामर्थ्यम् अतीव महत्तरं भवति। ताभ्यां सह प्रायेण 5,000 वर्षपर्यन्तं विष्णोः युद्धं प्रवर्तते। तावता देव्याः वक्रा दृष्टिः मधुकैटभयोः उपरि पतति। अतः मदोन्मत्तौ तौ मधुकैटभौ विष्णोः सकाशे पृच्छतः भवतः अतीव सामर्थ्यं वर्तते, भवान् आवाभ्यां सह युद्धं बहुकालात् कुर्वन्नस्ति, अतः यत्किञ्चिदपि वरमपेक्षते तत् प्रार्थयतु इति देव्याः सूचनाम् अवगत्य महाविष्णुः तौ द्वौ असुरौ पृच्छति, भवतोः संहारः मद्धस्तादेव भवेदिति। तावता स्वस्य प्रज्ञां परिवीक्ष्य तावपि जागर्यया विष्णुं पृच्छतः, अस्तु इदानीं तु समग्रः अपि प्रपञ्चः जलावृतः वर्तते, अतः यत्र जलं नास्ति तादृशे स्थाने आवयोः संहारं करोतु इति। तच्छ्रुत्वा महाविष्णुः स्वस्य शरीर अवयवेष्वेव तयोः स्वीकृतिं कृत्वा तयोः संहारं करिष्यति। तयोः द्वयोः शरीरयोः यः मेदोभागः तस्मादेव समग्रायाः पृथिव्याः संरचनं जातम्। अतः पृथिवीं वयं मेदिनी इति कथयामः। तयोः असुरयोः अस्थिभिः पर्वतादीनाम् उत्पत्तिः जाता। एवं समग्रप्रपञ्चोत्पत्तेः पूर्वप्रसङ्गे योगनिद्रायाः स्वरूपं प्रादुर्भूतम् अवगन्तुं शक्नुमः। तादृशी योगमाया प्रथमे दिने आराधिता।